नमो नमः। मम नाम जङ्गम शिरीषा चक्रवर्ती। अहं छात्रा अस्मि। अहम् आन्ध्रप्रदेशे कृष्णाजिल्ला विजयवाडनगरनिवासी। मम प्रायः 18 वर्षः। मम मातृभाषा तेलुगु। सर्वभाषाणां जननी संस्कृतमिति मम भावना। देवभाषा संस्कृते सर्ववेदानि, दर्शनानि, महापुराणानि, रामायण भारतादि इतिहासानि, महाकाव्यानि इत्यादि अपूर्व आध्यात्मिकसाहित्यवैभवम् अस्ति। एतत् सर्वं मम वारसत्वसम्पदा इति मम प्रगाढभावना। अहं प्रसिद्धनाट्यम् आन्ध्रप्रदेशे जन्य कूचिपूडिनाट्यसम्प्रदाये कलाकारिणी। एतत् कूचिपूडिनृत्यविशेषः वाचिकाभिनयम्। अद्य अहं भरतमुनिप्रणीतनाट्यशास्त्रम् अभ्यासं करोमि। अद्यतन 22 अध्यायः कण्ठोपाठं कुर्मः। 37 अध्यायशोभित 5750 श्लोकपर्यन्तं साङ्गोपाङ्ग अध्ययनं कर्तुं मम प्रधानलक्ष्यमस्ति। एतत् सुभाषितसंस्कृतं मह्यम् अत्यन्तं प्रयोजनकर सार्थक्यव्यासङ्गं भवति। मम आशयः JNS नाट्यवेदसंस्थाद्वारा संस्कृतभाषाव्याप्ति, भारतीयसाहित्यनाट्यकलाव्याप्तिकरणं। स्वस्ति, धन्यवादः।